मनयो मनयो गृहे गृहे मनयः मनयो वसन्ति वसन्ति मनयो मनयो वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवासैति मातृवासः देवायमिदं देवा देवायिनम् इदं मे इदमिदं मे सुमनस्य मानौ देवा देवा वसवो वसवो देवा देवा वसवः वसवो दीर्घं दीर्घं वसवो वसवो दीर्घं देवायुः आयुर्जायुः शतमानं भवति हृदायुः पुरुषश्रतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति मल्लिकार्जुन स्वामी कृपाकटाक्ष सिद्धिरस्तु राजकीय निर्दिना वैवर्तिरस्तु